आनन्दचिदघनाय तव सार्वकालिकस्फुरणेन सह निराकार साकार उभयरूपेण अभिव्यञ्जनम् उचितमेव। युगपदैव भगवतः शिवस्य मुक्तसंसारदशयोर्वर्णनम् अधिकृत्य एतादृशभावनाबोधकवस्तुति अवधूतचित्तस्य तत्र भक्ति कश्चित् भक्तीनां कश्चित् ग्रन्थः वर्तते तस्मिन् एकां वदत्युत समस्तभवप्रवृत्तिम् आहुरविमुक्तिमिति तमाम् अवस्थां प्रलय प्रलयिनीमपरामवस्थां संसारिणीमिति वदन्ति तवैव सन्तः। सन्तः सत्पुरुषाः एकां अपरामवस्थां परामवस्थां एकामवस्थां समस्त भव प्रवृत्ति च्युतः अर्थात यस्मात् विनिर्गतः तादृशी विमुक्ति अवस्था शांततमाम अवस्थां केचन विमुक्ति अर्थात मोक्षदशायां यादृशी अवस्था भवति तादृशी अवस्था कैश्चित् सद्भिः उच्यते। अपरेभ्यः स्थिर्जुतुभवः। ओम तत्सत् परब्रह्मणे नमः। इत्युद्भवप्रलयिनीमपरामवस्थां संसारिणीमिति वदन्ति तवैव सन्तः। मोधनी भवद्भिः सम्यक् श्रूयते न श्रूयते। प्रणम्यन्ते स्वामी चरण नारायण। भवतां ध्वनि सम्यक् क्षणं पदा अतः भवतां ध्वनि एकादो मंदा भविष्यति। एकातु एकावस्था शांततमा अवस्था यत्र समस्त भव प्रवृत्तिः संसरणं यत्र क्षीयते मुक्तिदशां सा अवस्था भवतः शांततमा अवस्था इति नाम्ना अभिधीयते। अपरा अवस्था तवैव अवस्था संसारिणी अवस्था यत्र स्थित्युद्भव प्रलयिनीम् अपरा प्राक्तन श्लोकस्य पूर्वार्धे या अवस्था निरूपिता सा परा अवस्था आसीत्। मुक्तानां मोक्षदशायां विश्वसंसरण वर्याया अवस्था भवति सा शान्ततमा अवस्था प्रथमावस्था यद्वा परावस्था अपरा अवस्था स्थित्युद्भव प्रलयिनीमपरावस्थां यस्मिन् जगज्जन्मादयः भवन्ति। स्थितिर्भवति उद्भवः भवति प्रलयः भवति। तत् अर्थक्रमात् पाठक्रमात् अर्थक्रमः बलीयान् भवति इति कृत्वा आदौ उद्भवः तदनन्तरं स्थितिः तदनन्तरं प्रलयिनी या अवस्था संसारिणी अवस्था सापि तवैव सन्तः। तत्र मोक्षावस्था यत्र विश्वसंसरणं न भवति अस्य मया उदाहरणं दत्तं। देशिकवर्यस्य तावान् भवति कलिलावस्थायां विष्णुन्वेषदशायां देशिकवर्यस्य यावान् प्रसरः कलिलावस्थायामपि तावान् भवति। तत्र देशिकजीपदेन परमशिवः उद्दिष्टः परमशिवस्य दृशेर्स्पारः प्रपंच प्रसरदशायां यावान् भवति तावानेव प्रपंचस्य कलिलावस्थायाम् अर्थात् कारणावस्थायां बीजभावम् आपन्नस्य प्रपंचस्य प्रमेयत्व वर्ज्य प्रमेयत्वरहिता प्रपंच प्रमेयत्व रहिता अवस्थायामपि तावानेव दृष्टेः स्फारः भवति। उभयस्त तवैव सन्तः वदन्ति। संसारदशाब्दे भवत्या एव भवतः एव और मोक्षदशायां संसरणच्युत समस्त भव प्रवृत्तिः संसरण यत्र संसरण प्रवृत्तिः प्रस्युता सापि भवतामेव। अतएव अत्र प्रसरदशायामपि भवानेव प्रसरदशां व्याप्नोति और विष्णुत्तीर्णदशां भवानेव व्याप्नोति इत्यत्र अभिप्रायः। अथ इदानीं खण्ड वस्तु निर्देशका आगमाश्रुतयः
यथानां वाचो वा न शाक्तं धाम विवृण्वन्ति। शाक्तं धाम ये खंड अर्थात के कस्य कश्चित् देश विशेषम लक्षीकुर्वाणाः श्रुतयः कुर्वत्यः श्रुतयः गिरयः गिरयः नाम ये वाणी इति पदवाच्याः सिद्धवाक् आगमाः ते खंड वस्तु विनिवेशित आशया तेषाम् आशयः कस्मिंश्चित् एक देश विशेषे वर्तते। त्वां नयन्ति परमेषु ते मखा अत्र भगवत्याः कस्मिंश्चित् एक देशे न स्तुतिर्न गिरो न चागमा खंडवस्तु विनिवेशिताशयाः श्रुतिः आगमः तत्सर्वं कस्मिंश्चित् एक उक्तं भगवता भाष्यकारेण स्वतन्त्रं ते तन्त्रं क्षितितलमभाति तरदिदम् चतुष्षष्ट्या तन्त्रैः प्रसवपरतन्त्रैः पशुपतिः स्वतन्त्र चतुष्षष्ट्या तन्त्रैः प्रसवपरतन्त्रैः पशुपतिः। इसके उत्तरार्धम श्लोकस्य द्वितीयः खण्डः न स्फुरति। स्वतन्त्रं ते तन्त्रं क्षितितलमिवाति अवाति तरदिदम् चतुष्षष्ट्या तन्त्रैः प्रसवपरतन्त्रैः पशुपतिः पशुपतिः चतुष्षष्ट्या तन्त्रैः तत्तत् अर्थात् खण्डवस्तु निर्देशकैः तन्त्रैः तत्तत् तत्तत् कश्चित् कश्चित् प्राप्तव्य विशेषम उद्दिष्ट तंत्राणां प्रवृत्तिर्भवति। चतुष्षष्टितन्त्राणां मन्यथा का आवश्यकता अस्ति। प्रसवपरतन्त्रैः प्रसुत पशुपतिः स्वतन्त्रं ते तन्त्रं क्षितितरमिव अवाति तरदिदम्। तव स्वतन्त्रं तन्त्रं पशुपतिः पृथिव्याम् अतीतरत् अवासीतरत्। तो ये श्रुति ही आगमाः वेदेन त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भव अर्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मानिति उक्त्या वेदानामपि आत्यन्तिक पुरुषार्थ प्रापकत्वं तत्र कष्टेनैव भवति। यतो हि आत्यन्तिक अतीव आस्तिकाः वेद प्रामाण्यस्य प्रमाणत्वेन वेद प्रमाणं स्वीकृत्य तत्र भवन्त्येव ते तेषां प्रवृत्तिः वेदाध्ययनादौ। किन्तु तेनैव वेदाध्ययनमात्रेणैव आत्यन्तिकपुरुषार्थस्य प्राप्तिर्न भवति। और त्वां नयन्ति परिमेषिते मखा मखः नाम मखः भवति यज्ञादिकम्। इति गगनचन्द्रिका सम्यक् न स्फुरति। निर्गतः किं नाम ये शिवमणि जी शिवमणि उपाध्याय भट्ट जी जी तनम इंतजाम शिव नारायण शिवमणि जी को कहते जी शिवमणि भ्राता अद्य प्रशिक्षण चलति तत्र पाठनार्थं कथा। ओ अच्छा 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 येषाम् इंटर्नशिप चलति। जी यत्र अवष्टम्भः जातः पीडीएफ अग्रे न सरति तत्र कस्यचित् वर्तते पीडीएफ इत्यस्य गगनचन्द्रिकायाः कः श्लोकः इदानीम् इदानीं स्वामीचरणा षडशीत्योत्तरं 200 श्लोकं द्विशतश्लोकः पठ्यताम्। न श्रुतिर्न च गिरौ न चागमः खण्डवस्तु विनिवेशिताशयः त्वां नयन्ति विनिवेशिताशयाः खण्डवस्तु विनिवेशिताशया खण्डवस्तु विनिवेशिताशयाः एवं अग्रे त्वां नयन्ति परमेशिते मखा यागयोगविधयश्च नेदृशीम्। त्वां नयन्ति परिमेषिते मखा यागयोगविधिनश्च न ईदृशेयि नेदृशीं यादृशी यद् भवत्याः पारमार्थिकं रूपं
तत्पारमार्थिकं रूपं कथं यज्ञयागादिभिः प्राप्तुं न शक्यते। यज्ञयाग त्वां नयन्ति परमेशि ते मखाः यज्ञाद्यध्ययनेन तदनन्तरं तस्मिन् उदितानां कर्मणाम् अनुष्ठानेन अपि भवत्याः पारमार्थिकं रूपम् आविष्कर्तुं न शक्नुवन्ति। अत्र भगवती एव यदा स्वात्मानं भक्तं प्रति आविष्करोति, प्रकटयति, प्रकटीकरोति, तदानीमेव भगवत्याः पारमार्थिकं रूपम् अधिगन्तुं शक्यते इत्यस्य अग्रे पठ्यताम्। नित्यतादिगुणलक्षिते पदे ज्ञानयोगमुखकल्पनापिते अम्बनत्व तदनुभूतिदायिनी त्वल्लयैकगुरुसंश्रयं विना। एकवारं पुनः पठ्यताम्। नित्यतादिगुणलक्षिते पदे ज्ञानयोगमुखकल्प यत् तव पदं कीदृशं, तत्पदं कीदृशं यत् स्तुतिपाठेन स्तुतिवचोभिः वेदवचोभिः आगमेभ्यः और आप्तप्रमाणेभ्यः अपि ज्ञातुं न शक्यते। तद्भवति तव नित्यता पदं, नित्यतादि नित्यं भवति, विपरीतेन भवति नित्यमलोकशक्तिधामता, स्वातन्त्र्यम्, अनादिप्रबोधत्वं, नित्यतृप्तिः और सर्वज्ञत्वम्। तो एभ्यः अतीतं यस्तव पदं तत् नित्यतादिगुणलक्षिते पदे ज्ञानयोगमुख ज्ञान योग मुख ज्ञान योग प्राधान्येन यद् भवत्याः यादृशं रूपं कल्प्यते, ज्ञान योग मुख कल्पना पठ्यताम्। ज्ञान योग मुख कल्पना नापिते कल्पनापि ते ज्ञान योग मुख कल्पना अपि तव पारमार्थिकं स्वरूपं किं विवरीकर्तुं न शक्नोति। अम्बनत्व तदनुभूतिदायिनी। तो ये तव कृपां विना, अर्थात तव अनुग्रहं विना, यावत् त्वं नानुगृह्णाति तावत् स्वपौरुषे नैव यत्नेन वेदाध्ययनेन आगमावलोकनेन तव पारमार्थिकं रूपम् अधिगन्तुं न शक्यते केनापि। कथमेतत्? यतो हि ये सर्वे खण्डवस्तु विनिवेशिताशयाः, तेषाम् आशयः खण्डवस्तुपरः, तेषाम् आशयः खण्डवस्तु अर्थात् तस्य अंशमात्रम् एव ते ज्ञापयन् सम्पूर्णं कार्ष्णेन असमन्तात् यद्भवत्याः पुरा यद् विष्णुरूपादीनाम् उल्लेखः आसीत् तादृशं विष्णुरूपत्वं एभ्यः निरूपितुं न शक्यते। श्लोक संख्या किं वर्तते एकवारं पुनः उच्यताम्। 87 श्लोक स्वामी चरण 287। अग्रिमं पठ्यताम्। व्योम भाव विनिवेष्टि चेतसः प्रातिभं जगदवेक्ष निंदिताः ये त्वमाभिशसि याननातरं तन्नयेन गुरुणां वीक्षितान्। हे अम्ब, अस्य अन्वयः क्रियते। हे अम्ब,
यागयोग विधयश्च नेदृशीं यागयोग त्वां नयन्ति परिवेष्टिते मता इदानीं षडशीतितमः पुनः एकवारम् अस्य विवरणम् अधीयते। त्वां नयन्ति परमेशिते मखा यागयोगविधयश्च नेदृशीम् ईदृशीं ते साः अपि न नयन्ति यागयोगविधयश्च त्वां न प्रापयन्ति इत्यस्य अर्थः। हे परमेशी नित्यैश्वर्यशालिनी श्रुतिर्वेदो न भवत प्रापिका गिरः सिद्धवचांसि नार्थसाधकानि खण्डवस्तूनि द्वैततत्त्वनिर्देशे निवेशितो ग्राहितः आशयो येषां तथा भूता आगमाः। अद्वैत केवलम् एक भैरवागमः वर्तते यत्र परमेश्वर्याः वा स्वात्मा भेदेन प्रतिपादनं भवति। अन्यत्र सर्वत्र शिवभक्तिरेव वर्तते। किञ्चित् भेदाग्रहपूर्वकं रौद्र और ये अन्येषां सर्वेषाम् एकादश विधानां श्रोतेषु आगमशास्त्र ये केचन आगमशास्त्राः यानि आगमशास्त्राणि अन्तर्भूतानि तेभ्यः भगवत्याः केवलं स्वरूपमात्रं द्वैतप्रथापूर्वकम् एव भगवत्याः निरूपणं भवति। ते प्रसिद्धामगा तथा भूतागम तैर्साक्तदर्शनानि ते प्रसिद्धामखाः इदानीं यज्ञादिरेव धर्मः तेन धर्मेण भगवत्याः साक्षात्कारः भवति इति चेत् उच्यते न नयन्ति न ईदृशीं यादृशी भवत्याः भवती परमार्थतः वर्तते तादृशीं यज्ञादिभिरपि न प्राप्नुवन्ति। यद्यपि उक्तं शास्त्रान्तरेषु यद कर्म धर्म निलयं प्रवदन्ति तज्ञा यज्ञादिकर्ममखिलं सकलं त्वमैव इत्थं विचार्य किमुच्यते नित्यं त्वदीय चरणौ शरणं प्रपद्ये। दुर्गाम्बिकायाः स्तवने एकः पृथ्वीरसाचार्यः लिखति यत् धर्म कर्म यत् किमपि वर्तते तत्सर्वं भगवत्या एव अधिष्ठितम्। फलदातृत्वं भगवत्या एव वर्तते किन्तु स्वतः आत्मनः दातृत्वम् आत्मानं यज्ञादिभिरेव भगवत्याः पारमार्थिकं स्वरूपम् अधिगन्तुं न शक्यते। अत एव ते केवलं द्वैतप्रधां अत्र यज्ञादिषु तु आणवोपायः भवति। तत्र भगवत्याः स्वरूपं कथमपि ज्ञातुं न शक्यते। अखण्ड अद्वयरूपां चिदानंद स्वातंत्र्य घनां शक्तिम् अनाराध्य शास्त्रान्तरोक्तयोगयागादिना तत्प्राप्तिः कथमपि न सुलभा सुकरा वा। शाक्तसमावेशं लाभाय शक्तिरेव उपास्या अन्यानि कार्याणि बुधाः आयासकराणि इति भावः वृथा आयासकराणि इति भावः। अतीव भगवत्या उपासनायाः सर्वं सिद्ध्यति और शास्त्रेषु कृतश्रमः अपि तान् अधिगन्तुं न शक्नोति भगवतीम् अधिगन्तुं न शक्नोति। तो ये स्वामी जी वो उक्तमेव अर्थं प्रकारान्तरेण पुनस्तौति। उपरि यदुक्तं यत् केवलं वेदपाठमात्रेण आगमावलोकनेन आप्तवचो वचांसि समाश्रित्य भगवत्याः पारमार्थिकं रूपम् अधिगन्तुं न शक्यते। त्वां नयन्ति परिमेषिते मखाः वाग याग योग विदयश्च ईदृशीं त्वाम् अर्थात् अत्र तिन्ति वाक्यशेषं समावेश्य न ईदृशीं यादृशी भगवती तादृशीं त्वां न नयन्ति इति अन्वयः। पारमार्थिकं रूपं भगवत्याः केवलं भगवत्याः कृपया एव भवति और तत्र स्वात्माभेदेनैव भवति। त्वां ध्यायन्ति चतुर्भुजां त्रिनयनां तद्रूपसंवित्तये। तत्र केनचित् रूपेण भगवत्याः तत्र सारस्वतं भवति। त्वां पाण्डुरपुण्डरीकपटलस्पष्टाभिरामप्रमहां सिञ्चन्तीमृतद्रवैरिव शिरो ध्यायन्ति मूर्धनि स्थिताम्
असुरान्तं विकटस्फुटाक्षरपदा निर्याति वक्त्राम्बुजात् तेषां भारति भारती सुरसरितकल्लोललोलोर्मिव भगवत्याः सरस्वत्याः मूर्धे स्थाने उत्तमाङ्गं सहस्रारदलपदमानि अभिषिञ्चन्तीं ध्यायतः सारस्वतं स्फुरति तेन लक्ष्मी न प्राप्त भवि जी स्वामी जरण। लक्ष्मी प्राप्त्यर्थं ध्यानं भवति आद्यत कुञ्जर कर्णताल करला धैर्यं भजन्ते स्त्रियः स्त्रियः तु तत्र उन्निद्राम्बुजः आदपत्र स्वभगा लक्ष्मी पुरो धावति तो भगवत्या केनचित् ध्यानेन लक्ष्मी प्राप्यते अन्येन ध्यानेन किं भवति सारस सारसं प्राप्यते केनचित् वष्ट्यादिकं भवति कामपुरुषार्थस्य प्राप्तिर्भवति जी गुणपेक्षणानां जायेत सत्प्रियतमो गुणपेक्षणानां तो एवं धर्मार्थ काम मोक्ष परिमिताः एव शास्त्राणि भवन्ति धर्मार्थ काम मोक्ष प्रतिपादन पराणि एव शास्त्राणि भवन्ति तेभ्यः साक्षात् धर्मार्थ काम मोक्ष प्रदात्क्रिया भगवत्याः दर्शनं न भवति अत एव तत्र भगवत्या ये एकान्तता तस्य कृते पृथक् भगवत्याः भैरवी आरभट रूपम ये भगवत्याः स्वरूपम पारमार्थिकं स्वरूपम अधिविजिगिषन्ति तेषां कृते भवति आरभट्या शशिखंड मंडित जटा जूटन्न मंडस्कृजाम भैरवी रूपम भगवत्या ये ध्यायन्ति चतुर्भुजां त्रिनयनां ते ध्यायन्ति चतुर्भुजां त्रिनयनां तद्रूप संवित्तये भगवत्याः पारमार्थिकं रूपं अधिगन्तुं भगवत्याः कश्चित् रूपविशेषः आराध्यते नित्यतादिगुणलक्षिते पदे नित्यतादिगुणलक्षिते पदे ज्ञानयोगमुखकल्पनापिते ज्ञानयोगमुखकल्पना अम्बनतपतनभूतिदायिनी हम्बनत्वदनुभूतिदायिनी संश्रयं विना त्वल्लयैकगुरुसंश्रयं विना धर्वादौ धर्वार्थकाम मोक्ष इत्यादिषु कश्चित् अन्यतमं पुरुषार्थं पुरुषार्थमात्रैक सम्पादनपराणां श्रुतिवाक्यानाम् आगमवाक्यानां सिद्धवाक्यानां परिशीलनेन भगवत्याः वाक्पारमार्थिकं रूपम् अधिगन्तुं न शक्यते कथम् अनुभूयते तव अनुभवः ये मूलाधारे कुण्डलिनी शक्तिरूपेण भगवत्याः यत् साक्षात्कारः भवति इडा पिङ्गला सुषुम्ना वज्रिणी चित्रिणी नाड्याः अभ्यन्तरे या नाडी भवति मूलाधारे तत्र सुषुम्ना नाड्याः मुखं स्वमुखेन पिदधति स्वयंभूलिङ्गं तारतन्त्रिवलयाकारं वेष्टयित्वा तत्र भस्त्रिका इत्यादि योगेन ताम् उत्थापयित्वा दण्डाहत इवोरगि यदानीं भगवत्याः कुण्डलिन्याः व्युत्थानं भवति तत् सर्वं केवलं मनः कल्पितं मुरं स्यात् ये मनसा कल्प्यते ये मनसा किं कल्प्यते मनः कल्पितं रूपं वरं स्यात् ये यतस्माभिः ध्यायेत ध्यायेयं रत्नपीठे शुककलरणितम् इत्यादि ध्यायेऽहम् इति उच्यते तो तत्र ध्यानश्लोके ध्यानं भवति मनः व्यापारमात्रं तादृशं रूपं परं स्यात् किन्तु भगवत्याः पारमार्थिकं रूपं सूर्यकोटिसमप्रभां यद्वा चन्द्रकोटिसुशीतलां ईदृशं सुषुम्ना नाड्याः अन्तर्वर्ती भगवत्या चित्सख्यात्मिकायाः यद्रूपं भवति तत् कथं प्राप्यते त्वल्लयैकगुरुसंश्रयं विना यः गुरुः त्वयि विलीनः गुरुः यदि तत्तो पार्थक्यमामृशति तो तेन अपि तादृशं भगवत्याः पारमार्थिकं स्वरूपं अधिगमयितुं न शक्यते भगवत्याः रूपं त्वल्लयेषु गुरुसंशयं विना यः
न अर्थात तदरूपतां प्राप्तः तर्हि भावनोपनिषदि लिखितं श्रीगुरुः परमकारणभूता शक्तिः कारणभूता शक्तिः गुरुरेव क्वचित् तु अन्यत्र आगमेषु गुरुः भवति गुरोः शक्तिरेव भवति परम तत्र साधयित्री किन्तु अन्यत्र गुरुरेव शक्तिः भवति इति रहस्यागमे गुरुरेव शक्तिः अम्बनत् तदनुभूतिदायिनी वल्लयैक संशयं विना हे अम्ब वल्लयैक वल्लयैकत्रस्य अर्थः मन्ये गुरुसंशयं विना गुरुम् अनाश्रित्य हे अम्ब तदनुभूतिदायिनी ज्ञानयोगमुखकल्पनापि ते न सम्भवति नित्यतादिगुणलक्षिते पदे ज्ञानयोगमुखकल्पनापि ते अम्ब न तदनुभूतिदायिनी ज्ञानयोगेन कतिविधाः योगाः भवन्ति जानाति जी स्वामी जी। चत्वारिंशत् अधिकाः योगाः भवन्ति कतिविधाः चत्वारिंशत्। चत्वारिंशत् योगाः भवन्ति तत्र कर्मयोगाः हठयोगाः ज्ञानयोगाः भक्तियोगाः लययोगाः मन्त्रयोगाः और किं किं न भवति तत्र योगेषु मन्त्रयोगाः और तत्र प्राणयोगाः निष्कामकर्मयोगः कर्मयोगः साङ्ख्ययोगः एवं योगानाम् अवान्तरभेदाः असङ्ख्याकाः सन्ति किन्तु येषाम् तेभ्यः भगवत्याः ज्ञानयोगमुखः ज्ञानयोगः सर्वोपरि मन्यते ज्ञानयोगः ज्ञानयोगः सर्वाधिकं मन्यते ज्ञानयोगस्य ज्ञानयोगमुखः ज्ञानयोगः प्रथमः मुख्यं येषां तेषां योगानां त्वयि कल्पनापि न विद्यते अर्थात ज्ञानयोगादिभिः चत्वारिंशत् अधिकेभ्यः योगेभ्यः भवत्याः तव तव तदनुभूति ज्ञानयोगमुखकल्पनापि ते तव अनुभूतिदायिनी न भवति तो तत् कथं भवति ज्ञानयोगमुख मुख योगेभ्यः तव कल्पना तव अनुभूति तव तस्य कल्पना अपि न भवति और अम्बनत्वदनुभूतिदायिनी त्वल्लयेषु गुरु संशयं विना यह गुरु कोई लयं प्राप्तः त्वद्भावं प्राप्तः तस्य संशयं विना तादृशं योगं न संभवति अतएव सर्वादौ गुरूपसदनं गुरोः कृपा एव अत्र आगमशास्त्रे सर्वाधिकं वर्तते एवं भावाभावविवर्जिते त्वल्लये गुरुसंस्थि तत्र नित्यतादिगुणलक्षिते पदे नित्यता भवति एकस्तु नित्यत्वं भवति अनित्यत्वप्रतियोगी द्वितीयः नित्यत्वं भवति सदैव नित्यं त्रैकालिकबाध्यत्वाभावः भवति नित्यत्वं ज्ञानयोगमुखकल्पनापि ते अम्बनत्तदनुभूतिदायिनि ज्ञानयोगमुख्यानां चत्वारिंशत् ज्ञानयोगः मुखः प्रमुखः येषां तादृशानां भेदान् समाश्रित्य तदनुभवस्य कल्पनापि न भवति तल्लयैक गुरु बिना त्वल्लयैक गुरु संशयं त्वयि लीनः त्वल्लयैक त्वयि नादात्मिका गुरुः नादात्मिकायाः भगवत्यां लयं विना तस्य अनुभवस्य त्वल्लयैक गुरु त्वत् लयैक गुरु संशयात् त्वयि लीनः यः गुरु यद्वा लययोगं विना लययोगः भवति अस्य नादयोगस्य पर्यायः
आनन्दलक्षणमनाहतनाम्नि देशे नादात्मना परिणतं तव रूपमीहे प्रत्यङ्मुखेन मनसा परिचीयमानं शंसन्ति नेतृसलिलैर्पुलचैश्चधन्याः ईदृशाः धन्याः गुरवः ये लययोगं समाश्रित्य त्वाम् आराधते तेषां समाश्रयं विना त्वदनुभूतिदायिनी नित्यदादिगुणलक्षितस्य लक्षितस्य पदस्य स्वप्नेऽपि कल्पना न भवति इति महाकवेरभिप्रायः। तव पदे ज्ञानयोगमुखकल्पना ज्ञानं च साधनत्वेन आश्रितं ज्ञानोत्पादकं शास्त्रं दर्शनं सत्सङ्गादि योगश्च चित्रज्ञानं भवति। तत्र ज्ञानं वस्तुतः सत्सङ्गस्य ज्ञान इति पदेन सर्वेभ्यः ये सत्सङ्गं वादे वादे जायते तत्प्रबोधः इत्यरीत्या सत्सङ्गसतां सङ्गेन यः बोधः जायते तस्यैव ज्ञानम् इति नाम भवति। अत्र ज्ञानं नाम स्वात्माभेदेन महावाक्यादिश्रवणं विना। महावाक्यादिश्रवणे तु शक्तिः वर्तते। अर्थस्य शब्दस्य अर्थाभिधायिनी या शक्तिर्वर्तते सा ईश्वरेच्छा, अर्थात् ईश्वरस्य इच्छा भवति। ईश्वरेच्छा नाम सा भवति ईश्वरस्य स्वातन्त्र्य इच्छाशक्तिः। स्वातन्त्र्यशक्तिः या अस्य मुखपदस्य ईदृशो अर्थस्यात् इति यया नियम्यते सा शब्दस्य अर्थेन संबंध नियामिका शक्तिर्भवति इच्छाशक्तिः अर्थात ईश्वरशक्तिः। ईश्वरस्य इच्छा एव शब्दार्थयोः संबंधस्य संधात्री शक्तिः इति वैयाकरणाः मन्यन्ते। ज्ञानयोगः चित्तवृत्तिरोगलक्षणो अष्टाङ्गयोगः। ज्ञानयोगो तावेव वादी यस्यां तादृशी कल्पना ज्ञानक्रियात्मका भावना मानसबौद्ध साधना वा सापि त्वदनुभूतिदायिनी त्वदप्रत्यदायिनी न। कथं न? यतो हि ज्ञानयोगस्य चितिः सर्वन्तिमे श्लोके किमति चितिशक्ति इति शक्तिप्रतिष्ठा। सा चित्शक्तिः अर्थात् सा चित्शक्तिः अपि भगवत्याः एव स्वरूपम्। ज्ञानयोगेन ज्ञप्तिमात्रत्वात् संवितशक्तिरपि भवत्याः एव स्वरूपम्। तो एभ्यः ज्ञानयोगेन कर्मयोगेन भगवत्याः केवलम् अंशमात्रं किञ्चित् एव भगवत्याः रूपम् अधिगन्तुं शक्यते। मानसबौद्धसाधना वा सापि तदुर्भूतिदायिना त्वद्भक्तिदायिनी न भवति। नित्यतादिगुण ज्ञानयोगादिसाधनोपाय त्वत्शरणागतिं विना त्वद्भक्तिप्रदायका न भवन्ति। कथम्? अतोऽहं विश्वरूपां तां न इष्टयोग्यमासि मोहिताश्चैव मोहमेषन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरी। या विष्णोः किं भवति? भुक्तिमुक्तिप्रदायिनी वैष्णवी शक्तिः भोगं प्रेष्यति मोक्षं च प्रेष्यति। गुरुतः शास्त्रतः स्वतः इति वचने जागरूपेऽपि गुरुप्राशास्त्रानुशीलनं प्रातिभं वा अनुष्ठानसाधनं कृपां विना न स्यात्। तो जागरूपेऽपि यदि जागरूपः भवति वेदे लिखितं जागरिमांसः तमिन्धति विष्णोर्यत्परमं पदम्। विष्णोर्जागरिमांसः समिन्धति। अतीव जागरूकाः आत्मनः स्वभावविषये आत्मनि परिकल्पितस्य अनात्मा प्रहाणविषये आत्मनः सजातीयप्रवाह विजातीयतिरस्कारादिविधौ ये अतीव जागरूकाः आसुक्तेरामृतं कालं नयेद् वेदान्तचिन्तया इति ब्रवाणाः जागरूकाः तेषामपि तत्शरणागतिं विना भक्तिप्रदायका न भवन्ति। गुरुकृपां शास्त्रानुशीलम् अविशास्त्रानुशीलनं मेधया बुद्धिव्यापारमात्रं एव भवति। अभ्यासातिशयेन शास्त्राणि परिशील्यन्ते। शास्त्रार्थश्च अधिगम्यते किन्तु शास्त्रस्य तात्पर्यभूतां शास्त्रं किं शास्त्रेषु किं वर्तते विभक् आद्येषु वाक्येषु च का तदन्या विवेशदीपेषु आद्येषु वाक्येषु च गातोज्ञा तदुपरिष्टाः शास्त्रेषु अन्या का खलु न कापि। कथं नास्ति? तदन्या का अर्थात्
प्रतिपाद्य रूपेण नहीं, मात्रकाक्षर रूपेण अक्षरात्मिका या भगवती वर्तते सापि तवैव रूपं तवैव रूपाणि सन्ति आद्येषु वाक्येषु च काद ममत्वगर्ते किमहं रकारे विभ्रामयति एतदतीव विष्णु। गुरुतः शास्त्रतः स्वतः इति वचने जागरूपे कृपा गुरुकृपा शास्त्रानुशीलनं प्रातिभं वा अनुष्ठान साधनं तत्कृपा विना न स्यादिति। अत्र कृपा भगवत्याः भवति किं कारुण्यशक्ति अनुग्रहात्मिका शक्तिः। यथा पंचकृत्येषु तत्तत् कृत्य प्रधानतया शक्तिः वर्तते। जागृतादि अवस्थासु तत्र भवति सृष्टिक्रिया स्थितिः संहार तत्र ज्ञान इच्छा क्रिया चित् परा पंचमी अनुग्रह कृत्य साधिका अनुग्रह कृत्य अनुग्रहात्मिका भगवती पराम्बा भवति। तया विना भगवत्याः वास्तविकं स्वरूपं परिगन्तुं न शक्यते। माहेश्वराभिनव गुप्ताचार्यः लिखति यत् माहेश्वरविनोगुप्ताचार्यः लिखति यत् परा तत्र परायाः एव अनुग्रहै तु पंचकृत्येषु सर्वाधिकं महात्म्यं भवति सर्वाधिकं भवति अनुग्रहकृत्यम्। तो अनुग्रहाय एव सृष्टिः अनुग्रहाय एव स्थितिः अनुग्रहाय एव संहारः अनुग्रहाय एव तिरोधानम् अनुग्रहाय एव तत्र अनुग्रहस्य अनुग्रहैकप्रयोजनः भगवती परमकारुणिका यावत् न कृपां न करोति केवलं तव भक्तिरेव एकां त्वां प्रापयितुं तम अन्यत् उपाय साध्यातु भगवती नैव भवति इति महाकवेरभिप्रायः। तदुक्तम् अवधूतसिद्धेन अस्य पूर्वं अवधूतसिद्धस्य काचित् कृतिः आसीत्। यत् खिद्यते कमलयोनिरपिस्तुवानः यत्खिद्यते कमलयोनिरपि स्तुवानः साक्षात् चतुर्भिरपि नाम मुखैर्भवन्तम् साक्षात् चतुर्भिरपि नामुखैर्भवन्तम् साक्षात् चतुर्भिरपि नाममुखैर्भवन्तम् तत्केवलं तव गुणस्तवन क्रियासु तत्के वयं तव गुणस्तव न क्रियासु भक्तिरिप्रमाणमित सर्वमिदं क्षमस्व। भक्ति प्रमाणमिति सर्वमिदं क्षमस्व। यस्य कमलयोनिः ब्रह्मा अपि यां स्तुनुवानः खिद्यते। हरिः कमलजोऽपि वा कः स्तोतुं यहार्हति कः स्तोतुं शक्तिमान् भवेत्। कमलयोनिः ब्रह्मा अपि यं संस्तुवन् खिद्यते यतोहि तव निरूपणं तत्र तव गुणानां परम्पारं प्राप्तुं न शक्नोति। साक्षात् चतुर्भिरपि नाम मुखैः भवन्तं यः कमलयोनिः स्तुवानः छिद्यते। तो कमलयोनिः वयम् एकमुखाः तत्केवलं तव गुणस्तवन क्रियासु भक्तिप्रमाणम् इति सर्वमिदम् अस्माकं स्तवन चेष्टाम् एव क्षमस्व। सर्वात्मना भक्तिभावेन प्रकर्षपदं प्रापयता भट्टनारायणेन स्तवचिन्तामणो भावपूरिते पूरितचेतसा अभानि निःशेषपार्थनीयाथ साधसिद्धिप्रधानतः त्वत्तः त्वद्भक्तिमेवाप्तुं प्रार्थये नाथ सर्वदा। निःशेष प्रार्थनीय अर्थ सार्ध सिद्ध निधानतः सार्ध सिद्धि निधानतः निःशेष यद्किमपि जनैः प्रार्थनीयत्वं स्यात् यत्किमपि जनाः स्वस्थः बुद्धिमान् भवतात् यत्किमपि प्रार्थयितुं शक्नोति तस्य अर्धसिद्धिनिधानतः तत्तु अर्धमेव भवति। यदि अर्धं प्रार्थ्यते अर्धं त्वया ततः दीयते तो तत्तः त्वद्भक्तिमेवापि भंजो आमर्दने तत्र विभागः भक्ति इत्यस्मिन् मन्ये कश्चित् क्लेशः अलङ्कारः वर्तते। तत्तः त्वद्भक्तिमेवाप्तुं प्रार्थये नाथ सर्वदा। अर्धभक्तं भवति अर्धभक्तं तत्तः त्वद्भक्तिमेवाप्तुं प्रार्थये सर्वथा तव भक्तिम् एव आप्तुं प्रार्थये। यतो हि त्वद्भक्त्या यत्किमपि साध्यते
स्वार्थम तद्भक्ति प्राप्यते त्वद्भक्त्या अवशिष्टम तद्भक्त्याः सर्वं प्राप्यते अतएव अहं तव भक्तिमेव प्राप्तुं प्रार्थये। अथेदानीं बाह्योपकरणसङ्घातोपहित यष्टिक्रमपक्षपातिनो अधिक्षेपपूर्वकं स्वेच्छयैव जगत्सर्वं निगिरति उद्गिरत्यपि निगिरणं निगिरति अर्थात वमनं करोति उद्गिरत्यपि निगिरणम् आत्मसात् करोति अलङ्ग्रास किं भवति चर्वणम् अटपाकः अटपाकः निगिरणम् और उद्गिरणं वमनम् इति नयेन स्वविरुद्धोपक्रमं निर्दुष्टम् अवलोक्य अवमतेभ्योऽपि त्वं शास्ता स्वविरुद्ध उपक्रमं निर्दुष्टम् अवलोक्य इति नयेन निर्दुष्टम् अवलोक्य अवमतेभ्योऽपि त्वं शश्वत स्वसमानवेश प्रकारज्ञापनाय चेष्टसे। मदान्तरे दर्शनान्तरेभ्यः अपि तत्रापि कश्चित् अन्योन्यविरोधः न आयाति तद्भूमिका सर्वदर्शनस्थितयः इति कः क्षेमेन्द्रः न ये क्षेमेन्द्रः तद्भूमिका सर्वदर्शनस्थितयः सर्वेषामेव दर्शनानां चार्वाकम् आरभ्य जैनबौद्धचार्वाकाः तदनन्तरं सांख्य योग न्याय वैशेषिक कर्ममीमांसा ब्रह्ममीमांसा शाक्त शैव वैष्णव शाक्त सौर वैष्णव शाक्त यत्रिक शाम्भव इत्यादि दर्शनेषु भवति एक तद दर्शनास्य अधिष्ठात्री रूपम आसाद्य विराजमान यस्य के कश्चित् अर्थान्तरः अपि ऊह्यते तद्दर्शनस्थितया प्रमात्र प्रमाण प्रमेय स्थितयः दर्शनानि भवन्ति स्वयमेव भवति प्रमात्र प्रमाण प्रमेय इति ग्राहिकाभावमापन्ना स्वात्मानं त्रेधा विभजति किन्तु तद्दर्शनस्थितया इति तत्र अधिकम् अर्थगर्भितं प्राप्यते। तो समेषां नास्तिक षड्दर्शनी आस्तिक पंचदर्शनी नास्तिक षड्दर्शनी नास्तिक पंचदर्शनी आस्तिक षड्दर्शनी नाम एकादश दर्शनीनां या काचन शक्तयः भवन्ति सा शक्ति तत्तद्दर्शनस्य अधिष्ठात्री भूत्वा कैलूषवत् नटवत् तत्तद्दर्शनभूमिकां नाटयति। व्योमभावविनिविष्टचेतसः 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 निन्दिता प्रातिभं जगदवेक्ष्य निन्दिताः प्रातिभं जगदवेक्ष्य निन्दिता प्रातिभं जगदवेक्ष्य निन्दिताः ये त्वमाविशसि याननारतं ते त्वमाविनारतं त्वन्नयेन गुरुणां वीक्षितान् त्वन्नयेन गुरुणां वीक्षितान् गुरुणा वीक्षितान् त्वन्नयेन वीक्षितान् ते या याननारतं या अनारतं त्वाम् आविशसि त्वम् आविशसि तान् त्वम् आविशसि अर्थात शक्तिपातस्य प्रक्रियायाः अत्र संक्षेपः वर्तते। व्योमभावविनिविष्टचेतसः व्योमे व्योमभावे येषां चेतांसि विनिविष्टाः अर्थात विलीनाः सन्ति तेषां जगदवेक्ष्य प्रातिभं जगदवेक्ष्य निन्दिताः ते प्रातभं अत्र क्रमदर्शन व्योमनो भावः शब्दगुणकत्वं रिक्तत्वम् अवकाशपदत्वेन शून्यत्वात् संगत्वादि उपेतम् तत्र विनिविष्ट अभिनिविष्टं चेतो येषां ते प्रतिभा शक्तिः तया निवृत्तं प्रातिभं शक्ति ये प्रातिभ प्रमाणं भवति शक्तिकर्तृकं शक्तिस्फुरणात्मकतया बहिस्थूलनीलपीतादिकतया स्फुरितं जगद् दृश्यप्रपञ्चं ज्ञात्वा बाह्योपकरण अभिनिवेशेन जगदुत्पत्ति उत्पत्तिक्रमम् आचक्षाणाः प्रवर्तकमतानुयायिनः परमाणु उपादानत्वेन सृष्टिरिति न्यायवैशेषिकाः सत्वरजतमसां त्रिगुणानां परस्परवैषम्योपनिपातान् सृष्टिरिति सांख्ययोगादिदर्शनपक्षपातिनः इत्येवं भूतास्ते तीर्थङ्कराः
यापकृष्टकल्पनया स्वयमेव निंदिता मलिनमान्यकता तिरस्करा अभूवन् जगदवीक्ष व्योमभाविनिविष्टचेतसा बौद्धादयः बौद्धाः व्योम नाम शून्यपर्यायत्वेन अपि व्योम इति आकाशः दर्श्यते व्योमभावविनिविष्टचेतसः प्रातिभं जगदवीक्ष निंदिता प्रातिभं जगद केवलं बुद्धिः संस्काराणां प्ररोहमात्रम् एव भवति यत् तत्र बौद्धानां पदे सर्वेपि बौद्धा बाह्यार्थापलापिनः भवन्ति ये घटपटादीनां या प्रतीतिः सा प्रतीभ्यः कथं साध्यते ये पृथुबुज्ञाकारः वर्तुलपृथुबुज्ञाकारः परमाणुसङ्घात एव घटार्याकारेण भवति सचु घट बुद्धिसन्निविष्ट एव मनसि बुद्धौ यः घटः स एव तस्य परमाणुसङ्घातः घटादि बुद्धिसंस्कारम् अनुसृत्य स एव घटः स एव परमाणुसङ्घात एव घटः इति बौद्धैकदेशिनः सः सौत्रान्त्रिकादयः एवं प्रतिपादयन्ति तदनन्तरं प्रतिप्रमाणव्यवहारयोः आश्रयः प्रमाता भवति बौद्धेषु यत्र प्रमितिप्रधानेन प्रमाणात्र भवति प्रमेयप्रधान्येन बौद्धानां सौत्रान्तिकादयः प्रमितिप्रधानेन भवन्ति क्षणिकविज्ञानवादिनः और प्रमासुः प्राधान्येन भवन्ति क्षणिकविज्ञानवादिनः और ये योगाचारः माध्यमकाः भवन्ति प्रमितिप्राधान्येन प्रमितिप्रमाणव्यवहारयोर् आश्रयः प्रमाता भवति एवं व्योमभावविनिविष्टचेतसाः प्रातिभम् एव जगदवेक्ष तत्र केवलं प्रतीतिमात्रं जगद् भवति संवित् स्फुरणा एव प्रतीतिः भवति क्षणानां तत्र उत्पत्ति भंग क्षणभंगात् एव क्षणभंग जीव ईश्वर क्षणिकत्व विज्ञान संतान धारायाः ईश्वर क्षण विज्ञान संतान धारायां मुच्छेदः भवति परमे पर भवति भवति परमार्थः इत्येव मनुवाना प्रातिभं ज्ञानं जगत् प्रातिभं तादृशं जगदवेक्ष्य निन्दिताः अर्थात् क्षमाः जी बॉबी जी समीचीनम् हाँ इजरा वज्रयानः ते त्वमाविशसि याननारदम् अत्र याननम् इति कश्चित् धातुः अपि शक्यते याननारदं यानने ये निरताः त्वन्मयेन गुरुणां वीक्षितान् त्वम् आविशसि ये एभ्यः निस्तीर्णाः अत्र ये न पर्यवसिताः त्वया उपकृताः ते एतान् उत्तीर्य त्वयि तादात्म्यापन्नाः सन्तः आननारताः याननारताः किन्तु ते न तु केषाञ्चित् आग्रह अत्र आग्रह प्रेरणा वा स्थिते त्वया किं क्रियते त्वन्नयेन गुरुणा बृहत्वात् महत्वात् च गुरुत्वं गभीरविचारवता तवनयेन क्रमेण क्रमाश्च संवित् वर्णक्रमाष्टम क्रमवृन्दक्रम महाक्रमा इत्यनेकैः तेन वीक्षितान् विशेषेण ज्ञानोत्सुकान् यान् स्वापकृष्टकल्पनया स्वयमेव अवमतान् अनारतान् निरन्तरं त्वम् उदारता आविशसि प्रविश्य बोधयसि ये तत्पत् नो चेत् सर्वो जनः ये असदाग्रहवताम् एव मतेषु पर्यवसितः स्यात् तत्तद्दुराग्रहेभ्यः तत्तदि किम् उच्यते अनेन ये संसारित्वं किं दुराग्रह कीलितत्वं संसारत्वं ये अन्य दुराग्रहेषु मतान्तरेषु दुराग्रहेण ये कीलितत्वं संसारित्वं दुराग्रह कीलितत्वं संसारित्वं दुराग्रहेण कीलितानां ततः भगवत्याः उपकृताः तावन्मात्रैक एभ्यः असदाग्रहिभ्यः कीलितुं न शक्यते ते स्वातन्त्र्येण मतात्मतम् अर्थात् सर्वोत्कृष्टं भगवत्या ब्रह्मविद्यात्मिकायाः मतम् आसाद्य ते परमं प्राप्नुवन्ति
विमुखान् अल्पज्ञानं विमुखान् अल्पज्ञान अवगमयितुं प्रौढप्राज्ञानामेव एष पन्थाः। तो विमुखाः के खलु ये एतद् असग्रहेषु पर्यवसिता चार्वाकादिषु ये पर्यवसिता बौद्धा जनादिषु ये पर्यवसिताः तावन्मात्रैकशरणाः तेषां शक्तिपातेन अत्र भगवता भाष्यकारेण एवं प्रोक्तं बृहदारण्यकोपनिषद भाष्ये ये एवं जानन्ति बौद्धादिभिः विस्थापितानाम् अपि बौद्धादिभिः ये विस्थापिता प्रस्थापिताः तेषामपि मुख्ये भगवत्याः उपकृताः ते मुख्ये अद्वैतसिद्धान्ते तेषामपि निर्वाहः जायते। अन्यत्रापि प्रोक्तं यत् भगवत्याः अनुग्रहीताः एव एतान् यद्वा भगवती तत्तत् दर्शनसम्बन्धी रूपमासाद्य एतान् ततः उपरि गमयति उपरि स्व समयाचारे स्थापयति। ते भवन्ति यावत् अल्पज्ञा तावत् विमुखाः तान् अवगमयितुं ज्ञानम् अवगमयितुं प्रौढज्ञानप्रस्ताज्ञानामेव एष पन्थः अर्थात् प्रज्ञामान्द्यादि दोषणेन आदौ भगवत्या तेषां प्रज्ञामान्द्यं निवार्यते तदनन्तरं तेषां चित्तैकाग्र्यतां सम्पाद्य तदनन्तरं ते स्वमते अर्थात् स्वसंविदाकारायां भगवत्याम् एतेषां स्थितिर्भवति। चित्तवृत्तिसंशोधनमन्तरा नास्त्युपायः चित्तवृत्तीनां संस्कारः भवति। अत्र संस्कारो हि नाम विकल्पसंस्कारः। चित्तवृत्तिः चित्तवृत्तयः आगमे विकल्प इति पदेन निर्दिश्यन्ते। विकल्पाः विमुखान् अल्पज्ञान् अवगमयितुं प्रौढज्ञानानाम् एष पन्थः। चित्तवृत्तिसंशोधनमन्तरा नास्त्युपायः चित्तवृत्तीनां संशोधनं स्वयं तु भवितुं न शक्नोति अतएव आपाततः गुरुरेव उपायः। सम्भ्रान्तचित्तानामिति हृदयं रहस्यम्। अथेदानीं पञ्चशक्तीनां स्वरूपनिरूपणपूर्वकं रागकालनियतीनां नामग्राहं परिचयं विविरिणोति। नित्यता त्वयि विभुत्वपूर्णते नित्यता त्वयि विभुत्वपूर्णते दृक्क्रियैश्वरसगोचरे च ते दिक्क्रिये सरसगोचरे च ये तानि तानि वियतीव शोभने तानि वियतीव शोभने रागवेदसकलाश्च भान्त्यथा। रागवेद सकलाश्च भान्त्यथा। पंचशक्तयः कंचुक पंचक हेतुभूता या पंचशक्तयः सन्ति नियति राग काल कला विद्या। नित्यता विभुत्वपूर्णते दृक्क्रिये स्वरसगोचरे तानि तानि वियतीव शोभने राग वेद सकलाश्च भान्त्यथा। राग वेद ये सकल रूपाः तस्मिन् आकाशे चिदाकाशे आकाशे यत आकाशे राग काल सकलाश्च भान्ति। राग काल सकलाः अर्थात ये सकलाः प्रलयाकला सकला विज्ञानाकलात् किंचित न्यूना भवन्ति। सकलाः प्रलयाकला विज्ञानाकला तो सकलाः रागवेद सकलाश्च वेद विद्यापि संग रागवेद सकलाः भान्त्यथ। तस्य राग काल नियतीनां नामग्राहं परिचयं विवृणोति अर्थात राग काल नियति विद्या राग काल नियति कला तत्र सर्वादौ किं भवति माया राग काल नियति कला और प्रकृति पुरुष एतेषां नामग्राहं परिचयं विवृणोति। एतेषां परिचयः कंचुक पंचक हेतुभूता याः काचन शक्तयः सन्ति मायाधस्तनीयाः माया प्रमातुः संकोच हेतुभूता आदौ तासाम् उल्लेखं विधाय तदनन्तरं तस्य व्योमवृत्ति घटितैव उल्लसत् अद्वयो जननी देवतागणः तावकोद्यमपदे उद्यमपदः शुद्ध विद्या
उद्यमपदेषु सर्वगः उद्यमपदे अन्तः परिस्पन्दयत् चैत्य संकोच चैत्य न तत्र चैत्य वर्ज्य चिन्मात्रावस्थायाम् अंतः स्पंदर्था शुद्ध विद्यायाः ईश्वर सदाशिव शक्ति शिव इत्यादि अंतर्मुखतया यदवस्थानं भवति उद्यमपदे द्रागविलापन पदम विना पीते न सिद्ध्येत इति वाक्यशेषः शक्तिपातं विना कंचुक पंचकानाम् अपनोदनं भवति अपनोदनं न भवति कंचुक पंचक संचित संवित कंचुक पंचक नोदन संवित संचित संवित प्रकाशिनी परां नवमी परास्तुति इत्यस्मिन् वर्तते कंचुक पंचक नोदन संचित संवित प्रकाशिनी परां नवमी ये कंचुक पंचकम किम कंचुक पंचकस्य भेदने कंचुक पंचकस्य अपनोदने या शक्तिः चित् शक्तिः अपेक्षते तस्याः चित् शक्तिपातं शक्तिपातः कथं भवति गुरोः शक्ति शिष्यन्तःकरणे प्रविश्य कंचुक पंचम कथम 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 अपहन कथम अपनु अपनहवत कथम अपहनुते और कथम च अंतः परिस्पंद इत्यादि द्वारेण शिवपर्यन्तं स्वप्रकाशात्म शिवेन तादात्म्यं भवति साधकस्य अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमात्मावभासिने। हरि नारायण। So, mano, game. Esa con una hora.